गिरिशाय
भिन्नते नमो नमस्ते नमः
वर्मिणे वर्मिणे च वर्मिणे वर्मिणे च वरोधिने वरोधिने च वरोधिने वरोधिने च वरोधिने वरोधिने च नमो नमश्च नमः नमो बिल्मिने बिल्मिने नमो नमो बिल्मिने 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 च वचने वचने च वचने वचने च वचने वचने च नमो नमस्ते नमः श्रुताय नमो नमः श्रुताय श्रुताय च श्रुताय च श्रुतसेनाय श्रुतसेनाय च श्रुतसेनाय श्रुतसेनाय च श्रुतसेनाय श्रुतसेनाय च सेनाय च श्रुतसेनाय वेदिका दुन्दुभ्याय दुन्दुभ्याय नमो नमो दुन्दुभ्याय दुन्दुभ्याय च दुन्दुभ्याय दुन्दुभ्याय च हनन्याय हनन्याय च हनन्याय हनन्याय च हनन्याय हनन्याय च हनन्याय हनन्याय नमो नमस्ते नमः कृष्णवे कृष्णवे नमो नमो कृष्णवे कृष्णवे च कृष्णवे कृष्णवे च प्रभृशाय प्रभृशाय च प्रभृशाय प्रभृशाय च प्रभृशाय च प्रभृशाय नमो नमस्ते नमः दूताय दूताय नमो नमो दूताय दूताय च दूताय दूताय च प्रहिताय प्रहिताय च प्रहिताय प्रहिताय च प्रहिताय प्रहिताय च प्रहिताय च प्रहिताय नमो नमस्ते नमः शङ्गिने शङ्गिने नमो नमो निशङ्गिने निषङ्गणे च निषङ्गणे निषङ्गणे च शङ्गिने सङ्गिने तेषु धिमते च तेषु धिमते तेषु धिमते नमो नमश्च नमः नमस्ते कृष्णेषवे तीक्ष्णेषवे नमो नमस्ते कृष्णेषवे तीक्ष्णेषवे च तीक्ष्णेषवे तीक्ष्णेषवे च तीक्ष्णेषवे इति तीक्ष्णा विषवे आयुधिने च आयुधिने आयुधिने च आयुधिन आयुधिने च नमो नमश्च नमः नमः स्वायुधाय स्वायुधाय नमो नमः स्वायुधाय स्वायुधाय च स्वायुधाय स्वायुधाय च स्वायुधायेति सो आयुधाय सुधन्वने सुधन्वने च सुधन्वने सुधन्वने च सुधन्वने सुधन्वने च सुधन्वने इति सो धन्वने नमो नमस्ते नमः श्रुत्याय श्रुत्याय नमो नमः श्रुत्याय श्रुत्याय च श्रुत्याय श्रुत्याय च वत्स्याय च वत्स्याय पथ्याय च पथ्याय पथ्याय च नमो नमश्च नमः नमः काट्याय काट्याय नमो नमः काट्याय काट्याय च काट्याय काट्याय च दीप्याय दीप्याय च दीप्याय दीप्याय च दीप्याय दीप्याय च नमो नमस्ते नमः सोद्याय सोद्याय नमो नमः सोद्याय सोद्याय च सोद्याय सोद्याय च सरस्याय सरस्याय च सरस्याय सरस्याय च सरस्याय सरस्याय च नमो नमश्च नमः नमो नाद्याय नाद्याय नमो नमो नाद्याय नाद्याय च नाद्याय नाद्याय च वैषन्ताय वैषन्ताय च वैषन्ताय वैषन्ताय च वैषन्ताय वैषन्ताय च नमो नमस्ते नमः कोप्याय कोप्याय नमो नमः कोप्याय गोप्याय च गोप्याय गोप्याय च वट्याय वट्याय च वट्याय वट्याय च वट्याय वट्याय च नमो नमश्च नमः नमो वर्ष्याय वर्ष्याय नमो नमो वर्ष्याय वर्ष्याय च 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 नमो नमस्ते नमः मेघ्याय मेघ्याय नमो नमो मेघ्याय मेघ्याय च मेघ्याय मेघ्याय च विद्युत्याय विद्युत्याय च विद्युत्याय विद्युत्याय च विद्युत्याय विद्युत्याय च विद्युत्याय इति विद्युत्याय नमो नमस्ते नमः ईध्रियाय ईध्रियाय नमो नमः ईध्रियाय ेभ्याय च तेभ्याय च तप्याय तप्याय च तप्याय आतप्याय च तातप्याय तप्याय च तप्याय नमो नमस्ते नमः वात्याय वात्याय नमो नमो वात्याय वात्याय च वात्याय वात्याय च रेष्म्याय रेष्म्याय च रेष्म्याय रेष्म्याय च रेष्म्याय रेष्म्याय च नमो नमश्च नमः नमो वास्तव्याय वास्तव्याय नमो
भवेत वैदिशं भवे मयो भवे मयो भवेत च मयो भवे मयो भवे मयो भवे च मयो भवेति मयः भवे नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय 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 च शङ्करायेति शङ्कराय मयस्कराय मयस्कराय च मयस्कराय मयस्कराय च मयस्कराय मयस्कराय च मयस्करायेति मयः कराय नमो नमश्च नमः शिवाय शिवाय नमो नमः शिवाय शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवतराय शिवतराय च शिवतराय शिवतराय च शिवतराय शिवतराय नमो नमश्च नमः देव्याय नमो नमः सेव्याय दीक्षाय च दीक्षाय दीक्षाय च गोल्याय च गोल्याय गोल्याय च गोल्याय गोल्याय च नमो नमश्च नमः नमः पार्याय पार्याय नमो नमः पार्याय भार्याय च भार्याय भार्याय च भार्याय भार्याय च भार्याय भार्याय च भार्याय भार्याय च नमो नमश्च नमः प्रतरणाय प्रतरणाय नमो नमः प्रतरणाय प्रतरणाय च प्रतरणाय प्रतरणाय च प्रतरणाय च प्रतरणाय उत्तरणाय उत्तरणाय च उत्तरणाय उत्तरणाय च उत्तरणायेतु च उत्तरणाय नमो नमश्च नमः नमः भार्याय भार्याय नमो नमः भार्याय भार्याय च भार्याय भार्याय च भार्यायेत्या भार्याय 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 च भार्याय आराध्याय च लाध्याय लाध्याय च भार्यायेत्या भार्याय नमो नमश्च नमः षष्ट्याय षष्ट्याय नमो नमः षष्ट्याय षष्ट्याय च षष्ट्याय षष्ट्याय च भेन्याय भेन्याय च भेन्याय भेन्याय च भेन्याय भेन्याय च नमो नमश्च नमः नमः सिकत्याय सिकत्याय नमो नमः सिकत्याय शिवत्याय च शिवत्याय शिवत्याय च प्रभात्याय प्रभात्याय च प्रभात्याय प्रभात्याय च प्रभात्याय प्रभात्याय च प्रभात्यायेति प्रभात्याय च हिरण्याय हिरण्याय नमो नमः हिरण्याय प्रपथ्याय प्रपथ्याय च प्रपथ्याय प्रपथ्यायेति प्रपथ्याय किं शिलाय नमो नमः किं शिलाय क्षयणाय क्षयणाय च क्षयणाय नमो नमश्च नमः वर्धिने च वर्धिने च वर्धिने च पुनस्तये च पुनस्तये पुनस्तये च गोष्ठाय गोष्ठाय नमो नमः गोष्ठाय गोष्ठायेति गोष्ठाय गृह्याय च गृह्याय गृह्याय च स्तव्याय स्तव्याय नमो नमः स्तव्याय गेह्याय गेह्याय च गेह्याय नमो नमश्च नमः पाट्याय च काट्याय काट्याय च वरेष्ठाय च गह्वरेष्ठाय च गह्वरेष्ठाय च